హైదరాబాద్ జీనోమ్ వ్యాలీలో ఐకార్ బయాలజికల్ సంస్థ కొత్త క్యాంపస్కు సీఎం రేవంత్ రెడ్డి శంకుస్థాపన చేశారు. ఆ లైవ్ చూద్దాం. स्वामाभि अभ्यभिरक्षतु विरक्षतु मभविक्षतु मम यजमानं रक्षतु शतमानं भवति शताय पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति अस्मिन् राजाच्योदकेन हारां समन्त्रपर्यन्ताभिवृद्ध्यर्थं त्रिगुणाचाराणाम् अखण्ड भारतावनि सकलख्याति विज्ञानानां सरस्वती रक्षणां पंडितपोषणां पौररक्षणादि संघरक्षणादि संघ पौरादित्यादि सहित सकल धर्मादित्यादि सहित अनुत्वादक वाचक सत्यानुष्ठान सर्वदा योग्यताभिवृद्धस्तु श्रीमन्तो महन्तो गुरुनन्तो सत्यवेदाच्योदकेन अस्य यजमानस्योदकेन पूर्वदिग्भागे शाश्वतानां इन्द्रराज्याधिकारसिद्धिरस्तु श्रीमन्तो महन्तो गुरुनन्तो दक्षिणदिग्भागे श्रीमन्तो महन्तो गुरुनन्तो पश्चिमदिग्भागे वरुणाशीर्वचनोज्योदकेन सुजलानां सुपुष्टीनां सुफलानां संकल्पप्रसादसिद्धिरस्तु श्रीमन्तो महन्तो गुरुनन्तो उत्तरदिग्भागे कुबेराशीर्वचनोज्योदकेन सकल धनकनक वस्तुवाहन समृद्धिरस्तु श्रीमन्तो महन्तो गुरुनन्तो दिग्भागे समस्त देवताशीर्वचन सिद्धिरस्तु श्रीमन्तो महन्तो गुरुनन्तो दिग्भागे ब्राह्मण सहित सकलाशीर्वचन फल सिद्धिरस्तु श्रीमन्तो महन्तो गुरुनन्तो प्रजाभ्यां परिपालयन्तां न्यायेन मार्गेण महिषाः ओ ब्राह्मणेन चक्रभस्त्रं लोकान् समस्ताः सुखिनो भवन्तु। ओम शान्ति शान्ति शान्तिः। వద్దంటుంటే